स महिमन्दो जायाञ्जगोरुकः पादो स विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदेत्पुरुकः पादो सेहावपुनः ततो विद्वाङ्ग्रामशासनानशने अभिततोभिराडजायतभिराजो अभिपूरुकः स जातो अत्यरिजत पश्चात् भूमिमथो पुरः तस्मादेन सर्वभूतः संहृतं दिखदायम् चंदन पेदा चंदन का टिक्का पेदा था। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं मारुहारुकमिव बन्धनानि ओम गन्धद्वारं रादर्शां ओम औषधिः प्रतिमोदधं पुष्पवतीः प्रसूवतीः स्वायवसद्भरिद्भिरुलः भारविष्णवः धूपं दीपं हरिः ओम धूरसि धूर्वधूर्वन्तं धूर्वतं ज्योत्स्मान् धूर्वतितं धूर्वयं भयं धूर्वामः देवानामसि पण्डितमं बभितमं कृष्णतमं ओम श्री गुरुचरणकमलेभ्यो नमः धूपमभिभावयामि दीपं दर्शयामि ओमन्नपदेन सनो मेहि जनमिवस्मिना प्रप्रदातारं तारकेन्द्रजन्म देहि विपदेशं चतुष्पदे अखण्डमण्डलाकारं व्यापितं येन चराचरं सदपदं श्रीगुरवे नमः श्रीगुरुचरणकमलेभ्यो नमः।